श्री गणपति अथर्वशीर्ष। श्री गणेशाय नमः। ओम भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्येमाक्षभिर्यजत्रा, स्थिरैरङ्गैस्तुष्टुवासहस्तनुभिः। व्यशेम देवहितं यदायुः। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति न पूषा विश्ववेदाः, स्वस्ति नस्ताक्षो अरिष्ठनेमि, स्वस्ति न बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं, ऋतं वच्मि सत्यं वच्मि। अवत्वमाम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्धातात् अवधरातात्। सर्वतो मा पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मय, त्वं वाङ्मयस्त्वं ब्रह्ममय, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि लयप्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं वस्त्रात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थिरोऽस्ति नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूभुरस्वरोम। गुणादिं पूर्वमुच्चार्य वर्णादिदन्तनन्तरम् अनुस्वारपरतर अर्धेन्दुलसितं तारेण्यरुद्रम् एतन्तवमनुस्वरूपं। गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारपाश्चात्यरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सहिता सन्धिः शेषा गणेशविद्या गणकऋषिः निच्छुद्रायत्री छन्दः गणपतिर्देवता। ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पारामकुशधारिणं रदञ्च वरदहस्ते विर्भाणं मूषकध्वजं रक्तलम्बोदरं शूर्पकर्णं रक्तवाससं रक्तगन्धानुर्लिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनदेवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्याद्यो प्रकृते पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनार्वरः। नमो व्रातपतये, नमो गणपतये, नमः प्रथमपतये, नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतथर्वशीर्षयोदिते स ब्रह्मभूयाय कल्पते, स सर्वविघ्नैर्न बाध्यते, स सर्वथा सुखमेधते। सायमधायिनो दिवसकृतं पापनाशयति, प्रातरधियानो रात्रिकृतं पापनाशयति।
सायप्रात प्रायुजानो पापोन्भवति सर्वत्राधियानोऽस्पविघ्नो भवति धर्मार्थकामोक्षं च विन्दति इदमथर्वशीर्षं शिष्याय न देयं यो यदि मोहाददास्यति स पापीया न भवति सहस्रावर्तनात् ययं काममदिते तन्तम्नेन साधयेत अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थत्यां मनश्शन्न जपति स विद्यावान्न भवति इत्यर्थवर्णवाक्यं ब्रह्मद्यावरणं विद्यात् न बिभेति कदाचनेति यो दुर्वाकुरैर्यजति स वेश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधान्वान् भवति यो मोदकसहस्रेण यजति संवाञ्छितफलं वाप्नोति यसाज्यसमिद्धिर्यजति स सर्वं लभते अष्टो ब्राह्मणाना सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यगृहे महानद्या प्रतिभासन्निधो वा जपत्वा सिद्धमन्त्रो न भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्भवति य एं वेद इत्युपनिषद ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवा सहस्तनुभिः व्यशेम देहहितं यदायुः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्ठनेमि स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः।